चक्रेश्वरि अतुलमङ्गलम् अन्धे अन्धिन्यै अभयप्रदायिनि आज्ञा चक्रेश्वरि अतुलमङ्गलम् मोहे मोहिनी महिवाराहि मत्सवाराहि महितमङ्गलम् मोहे मोहिनी महिवाराहि मत्सवाराहि महितमङ्गलम् शङ्खिनी चक्रिणी श्रीचक्रवासिनि शूलखड्गगदाहस्तशुभमङ्गलम् शङ्खिनी चक्रिणी श्रीचक्रवासिनि शूलखड्गगदाहस्तशुभमङ्गलम् नित्यायै वेद्यायै नीलमणिप्रभाय कोलमुखे श्रीमुखे नित्यमङ्गलम् नित्यायै वेद्यायै नीलमणिप्रभाय कोलमुखे श्रीमुखे नित्यमङ्गलम् भक्तजना पोषका भैरवी भार्गवी बीजाक्षररूपिणी भूरि मङ्गलम् भक्तजना पोषका भैरवी भार्गवी बीजाक्षररूपिणी भूरि मङ्गलम् जगदीश्वरि जय भैरवि श्रीललिता सजीवेशि वार्ताळिपोत्रिणि जय मङ्गलम् जगदीश्वरि जय भैरवि श्रीललिता सजीवेशि वार्ताळिपोत्रिणि जय मङ्गलम् समया संकेता सद्गतिदायिनि स्वप्नवाराहि सर्वमङ्गलम् समया संकेता सद्गतिदायिनि स्वप्नवाराहि सर्वमङ्गलम् वैष्णवी शाम्भवी श्रीविद्याशारदा भगवती भारती सत्वरदमङ्गलम् वैष्णवी शाम्भवी श्रीविद्याशारदा भगवती भारती सत्वरदमङ्गलम् महाराज्ञि महासेन मन्त्रयन्त्रस्वरूपिणि जय सिन्धूरा पूजित विजयमङ्गलम् महाराज्ञि महासेन मन्त्रयन्त्रस्वरूपिणि जय सिन्धूरा सकल शुभफल प्राप्त्यर्थं समस्त కానీ ఆ దేవతామూర్తి మహత్యము అనేటువంటిది భద్రాయ రామచంద్రాయ వేదసే రాధాయ రాధాయ శ్రీదాయ పదయే నమః స్వాహా अधिदेवता प्रतिदेवता सहित भगवते बुधग्रहाय स्वाहा बुधग्रहाय नमः बृहस्पति ग्रह होते योगः स्वाहा